ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे तत्र वयम् आदौ तावत् स्तम्भुसिबुसहाञ्च्यङि इति सूत्रं पठितवन्तः। तत्र अवाचालम्बनाविदूर्ययोः इत्यस्य सूत्रस्य इदं सूत्रं निषेधं करोति इति अस्माभिः सूत्रार्थं पठित्वा ज्ञातं। तत्र उपसर्गनिमित्तः येषां सस्य शः न स्यात् चङि इति सूत्रस्य अर्थः दृष्टः। अत एव अवातस्तम्भत इति लुङि चङि परतः षत्वं नाभूत्। अभ्यासात् परतः तु विद्यमानस्य सकारस्य षत्वं भवत्येव। ततः नैव तद् अत्र न, तद् पर्यसीषिवत् इत्यत्र सिवु इति धातोः पर्यसीषिवत् इति उदाहरणं दृष्टम्। अत्रापि अत्र भिन्नसूत्रेण परिनिविभ्यः सेवसित इत्यादिना सूत्रेण प्रकृते षत्वस्य प्राप्तिः भवति, परन्तु एतेन सूत्रेण तत्र निषेधः क्रियते। ततः न्यसीषहत् इति सः शः मर्षणे इति धातोः उदाहरणं दृष्टं। तदनन्तरं तत्र विशिष्टः कश्चन सिद्धान्तः कः इति चेत् बहिरङ्गोऽपि उपधा ह्रस्वः द्वित्वात् प्रागेव प्रवर्तते। तत्र द्वित्वम् अन्तरङ्गम् अस्ति चेदपि न प्रवर्तते। तत्र ओणेः ऋदितकरणं लिङ्गं भवति इत्युक्तं। नाम ओण्ऋधातौ ऋदितकरणम् एव तत्र ज्ञापकं भवति। तत्र यदि द्वित्वमादौ स्यात् तर्हि तत्र उपधाभूतः ओणेः ओकारः एव न लभ्येत। यदि उपधात्वेन ओणेः ओकार एव न लभ्येत तर्हि तस्य ओकारस्य स्थाने तत्र ह्रस्वस्यापि णौचङ्ग्युपधाया ह्रस्वः इत्यनेन ह्रस्वः प्राप्तः न भवति। कुतः? यतोहि उपधाया एव ह्रस्वः उच्यते। अतः तत्र ऋदित्करणं यदि कोऽपि वदति यत् नाग्लोऽपि शास्त्रुदिताम् इत्येतस्य प्रवृत्त्यर्थं तर्हि तन्न तत्र युज्यते। अतः ऋदित्करणं व्यर्थं सत् ज्ञापयति यत् बहिरङ्गोऽपि उपधा ह्रस्वः द्वित्वात् प्रागेव भवति इति। तथा चेत् ऋदित्करणं सावकाशं भवति। किञ्च तत्र नाग्लोऽपि शास्त्रुदिताम् इत्येतस्य प्रवृत्त्या ह्रस्वाभावे सति औणिणत् इति रूपं च तत्र लब्धं भवति, सिद्धं भवति इति तत्र कश्चन सिद्धान्तः पठितः। इदानीम् इमानि उदाहरणानि आटिटत्, आशिषत् इत्यादीनि सर्वाण्यपि उदाहरणानि यानि साधितानि अस्माभिः तानि तु उपधा ह्रस्वत्वे वा
उपधा ह्रस्वा भावे वा लभ्यन्तेव खलु। उपधा ह्रस्वः न कृतः चेदपि आडागमे सति आटश्चेति वृद्धौ आटिटत् आशिषत् इत्यादि निषेत्स्यन्ति एव खलु। अतः किमर्थं बहिरङ्गोऽपि उपधा ह्रस्वः द्वित्वात् प्रागेव इति वक्तव्यम् इति चेत् तस्य वस्तुतः प्रयोजनं तु माङः योगे एधवृद्धौ इति धातोः ण्यन्ताल्लुङि प्रयोजनं भवति। मा भवान् इति धत् इति। तत्र यदि ह्रस्वः न स्यात् तर्हि एदिधत् इति रूपम् अनिष्टं स्यात्। ह्रस्वत्वे सत्येव मा भवान् इदिधत् इति माङः योगे तत्र आडागमः न भवति इति वयं जानीमः। मा भवान् इदिधत् इति रूपं च तत्र सिद्धं भवति इति एतावती सिद्धान्तचर्चा अस्माभिः गते पाठे कृता। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। मा भवान् इदिधत् इति एध इ अत इति स्थिते पूर्वं द्वित्वप्रवृत्तौ धी इत्यस्य द्वित्वे पश्चादेकारस्य ह्रस्वो न स्यात्। द्वित्वात् प्रागेव उपधा ह्रस्वे तु इध इ अत् इति स्थिते धी इत्यस्य द्वित्वे माङ् योगादाडभावे इदिधत् इति इष्टं सिद्ध्यतीत्यर्थः। ननु च भवान् प्रेतिधदित्यत्र प्र इदिधदिति स्थिते कृते अपि ह्रस्वे एकदेशविकृतन्यायेन एधधातुत्वात् एत्येधत्यूट्सु इति वृद्धिः स्यादित्यत आह। एजादावेधतौ इति अवर्णादेजाद्योरेव एजाद्योः एत्येधत्योः इति व्याख्यातत्वादिति भावः इति तत्र पठितम्। अस्मिन् इति व्याख्यायाः एतावत्पर्यन्तः भागः पठितः। तत्र वयम् एधधातोः ण्यन्तस्य रूपाणि वदन्तः स्मः। तस्य सर्वाणि रूपाणि वदिष्यामः। तत्र माङः प्रयोगे सत्यपि वयं लुङि विशेषसहितानि रूपाणि वदिष्यामः। तत्र एतावता एधः ण्यन्तस्य लटि एव परस्मैपदे आत्मनेपदपक्षे च रूपाणि उक्तानि सन्ति अस्माभिः इति एतावान् विशेषः गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे णिच् प्रकरणस्यास्य पञ्चमः पाठः प्रवृत्तः अभूत्। मित्राणि, अधुना तावत् णिच् प्रकरणस्यास्य अस्माकीने क्रमे तत्र षष्ठः पाठः आरब्धः भवति। षष्ठे अस्मिन् पाठे तत्र आदौ एधधातोः रूपाणि कथयामः। तत्र लिटि परस्मैपदपक्षे एधयाञ्चकार नैव लटि एव न, अस्माभिः लट आरभ्य लुटङ् यावत् रूपाणि उक्तानि आसन्। सत्यम्, इदानीं तावत् लृटि रूपाणि वक्तव्यानि सन्ति। अस्तु, परस्मैपदपक्षे एधयिष्यति एधयिष्यतः एधयिष्यन्ति एधयिष्यसि एधयिष्यथः एधयिष्यथ एधयिष्यामि एधयिष्यावः एधयिष्यामः। आत्मनेपदपक्षे एधयिष्यते एधयिष्येते एधयिष्यन्ते एधयिष्यसे एधयिष्येथे एधयिष्यध्वे एधयिष्ये एधयिष्यावहे एधयिष्यामहे। लोटि परस्मैपदपक्षे एधयतु एधयतात् एधयताम् एधयन्तु एधय एधयतात् एधयतम् एधयत एधयानि एधयाव एधयाम। आत्मनेपदपक्षे एधयताम् एधयेताम् एधयन्ताम् एधयस्व एधयेथाम् एधयध्वम् एधयै एधयावहै एधयामहै। तत्र लङि परस्मैपदपक्षे आटश्च आडजादीनाम् आटश्च इति भवति। अतः ऐधयत् ऐधयताम् ऐधयन् ऐधयः ऐधयतम् ऐधयत ऐधयम् ऐधयाव ऐधयाम। आत्मनेपदपक्षे ऐधयत ऐधयेताम् ऐधयन्ताम्
ऐधयन्त ऐधयस्व ऐधयेथां नैव नैव पुनः वदामि ऐधयत ऐधयेताम् ऐधयन्त ऐधयथाः ऐधयेथाम् ऐधयध्वम् ऐधये ऐधयावहि ऐधयामहि विधिलिङ्गे परस्मैपदपक्षे एधयेत् एधयेताम् एधयेयुः एधयेः एधयेतम् एधयेत एधयेयम् एधयेव एधयेम आत्मनेपदपक्षे एधयेत एधयेयाताम् एधयेरन् एधयेथाः एधयेयाथाम् एधयेध्वम् एधयेय एधयेवहि एधयेमहि ततः आशीर्लिङ्गे परस्मैपदपक्षे एध्यात् एध्यास्ताम् एध्यासुः एध्याः एध्यास्तम् एध्यास्ता एध्यासम् एध्यास्व एध्यास्म आत्मनेपदपक्षे एधयिषीष्ट एधयिषीयास्ताम् एधयिषीरन् एधयिषीय एधयिषीयास्थाम् एधयिषीढ्वम् एधयिषीय एधयिषीवहि एधयिषीमहि लुङि माङः अभावे नाम माङः अप्रयोगे सति आडजादीनाम् आटश्च इति सूत्रद्वये प्रवृत्तौ सत्यां परस्मैपदपक्षे ऐदिधत् ऐदिधताम् ऐदिधन् ऐदिधः ऐदिधतम् ऐदिधत ऐदिधम् ऐदिधाव ऐदिधम आत्मनेपदपक्षे ऐदिधता ऐदिधेताम् ऐदिधन्त ऐदिधथाः ऐदिधेथाम् ऐदिधध्वम् ऐदिधे ऐदिधावहि ऐदिधामहि लृङि परस्मैपदपक्षे ऐधिष्यत् ऐधिष्यत नैव ऐधयिष्यत् ऐधयिष्यताम् ऐधयिष्यन् ऐधयिष्यः ऐधयिष्यतम् ऐधयिष्यत ऐधयिष्यम् ऐधयिष्याव ऐधयिष्याम आत्मनेपदपक्षे ऐधयिष्यत ऐधयिष्येताम् ऐधयिष्यन्त ऐधयिष्यथाः ऐधयिष्येथाम् ऐधयिष्यध्वम् ऐधयिष्ये ऐधयिष्यावहि ऐधयिष्यामहि अपि च माङः प्रयोगे चेत् नाम यः मुख्यः विचारः अत्र अस्माकं प्रवृत्तः माङः प्रयोगे चेत् मा भवान् प्रेदिधत् अथवा इदिधत् प्र इति उपसर्गं न योजयामः चेत् मा भवान् इदिधत् मा भवान् इदिधतां मा नैव मा भवन्तौ इदिधतां बहुवचने मा भवन्तः इदिधतं मध्यमपुरुषे मा त्वम् इदिधः एवं खलु मा युवाम् इदिधत्तं मा यूयम् इदिधत उत्तमपुरुषे मा अहम् इदिधं मा आवाम् इदिधाव मा वयम् इदिधाम इति इमानि रूपाणि अत्र भविष्यन्ति यदादाय अत्र अस्माभिः यत् सिद्धान्तम् आदाय अस्माभिः अत्र अयं प्रयोगः दृष्टः तस्य रूपाणि तु एवं भवन्ति अत्र लुङि अस्तु ततः लृङि परस्मैपदपक्षे ऐधयिष्यत् ऐधयिष्यताम् ऐधयिष्यन् ऐधयिष्यः ऐधयिष्यतम् ऐधयिष्यत ऐधयिष्यम् ऐधयिष्याव ऐधयिष्याम इति इमानि अत्र रूपाणि भवन्ति समीचीनम् एवञ्च अयं विशिष्टः विचारः यत् बहिरङ्गोऽप्युपधाह्रस्वः द्वित्वात् प्रागेव प्रवर्तते इति ओणेः हृदित्करणाल् लिङ्गात् इति अयं विषयः कदाचित् अग्रेपि अस्माकं पुरतः यदि उपस्थितः स्यात् तर्हि अनुपदमेव अस्माकं बुद्धौ अत्रत्यः एषः सिद्धान्तः उपस्थितः भवतु तया दृष्ट्या अत्र विषयस्य दृढीकरणम् अस्माभिः कर्तव्यं स्यात् इदानीम् अग्रे नन्द्राः संयोगादयः इति पठितस्य सूत्रस्य विषये अथवा तत्सम्बद्धस्य विषयस्य कश्चन विचारः अत्र प्रतिपाद्यमानः अस्ति तत्र व्याख्याता तु साक्षात् कथयति
औन्दिदत् औन्दिदत् इति औन्दिददिति इति कथयति। परन्तु कोऽयम् अत्र धातुः तस्य णिचि कथं रूपाणि भवन्ति इति आदौ वयं पश्यामः। प्रकृते उन्दीक्लेदने इति रौधादिकः धातुः भवति। अस्य च तत्र अस्माभिः उनत्ति इत्यादीनि रूपाणि दृष्टानि। अस्मात् हेतुमण्णिचि सति उन्दि इति धातुः भवति। अस्य लट आरभ्य आशीर्लिङ्गं यावत् रूपाणि वदामः ततः लुङि अत्र कोऽयं विशेषः चर्च्यमानः अस्ति तं विशेषं नन्द्रासंयोगादयः इति द्वित्वविधायकं सूत्रं पुरस्कृत्य, यच्च सूत्रं पूर्वं पठितमेव अस्ति, पुरस्कृत्य वयम् अत्र चिन्तनं करिष्यामः। तत्र उन्दि इत्येतस्य लटिपरस्मैपदपक्षे उन्दयति, उन्दयतः, उन्दयन्ति, उन्दयसि, उन्दयथः, उन्दयथ, उन्दयामि, उन्दयावः, उन्दयामः। आत्मनेपदपक्षे उन्दयते, उन्दयेते, उन्दयन्ते, उन्दयसे, उन्दयेथे, उन्दयध्वे, उन्दये, उन्दयावहे, उन्दयामहे। लीटिपरस्मैपदपक्षे उन्दयाञ्चकार, उन्दयाञ्चक्रतुः, उन्दयाञ्चक्रुः, उन्दयाञ्चकर्थ, उन्दयाञ्चक्रतुः, उन्दयाञ्चकार, उन्दयाञ्चक्र इति बहुवचने, उन्दयाञ्चकार, उन्दयाञ्चकर, उन्दयाञ्चक्रुव, उन्दयाञ्चकृम। भुवि लिटि उन्दयां बभूव, उन्दयां बभूवतुः, उन्दयां बभूवुः, उन्दयां बभूविथ, उन्दयां बभूवथुः, उन्दयां बभूव, उन्दयां बभूव, उन्दयां बभूविव, उन्दयां बभूविम। असिलिटि उन्दयामास, उन्दयामासतुः, उन्दयामासुः, उन्दयामासिथ, उन्दयामासथुः, उन्दयामास, उन्दयामास, उन्दयामासिव, उन्दयामासिम। ततः आत्मनेपदपक्षे उन्दयाञ्चकार, उन्दयाञ्चक्रतुः, उन्दयाञ्चक्रुः, उन्दयाञ्चकर्थ, उन्दयाञ्चक्रथुः, उन्दयाञ्चक्र नैव, उन्दयाञ्चक्रे, उन्दयाञ्चक्राते, उन्दयाञ्चक्रिरे, उन्दयाञ्चकृषे, उन्दयाञ्चक्राथे, उन्दयाञ्चकृढ्वे, उन्दयाञ्चक्रे, उन्दयाञ्चक्रुवहे, उन्दयाञ्चकृमहे इति लिटिरूपाणि भवन्ति। लुटिपरस्मैपदपक्षे उन्दयिता, उन्दयितारौ, उन्दयितारः, उन्दयितासि, उन्दयितास्थः, उन्दयितास्थ, उन्दयितास्मि, उन्दयितास्वः, उन्दयितास्मः। समीचीनम्। लृटिपरस्मैपदपक्षे उन्दयिष्यति, उन्दयिष्यतः, उन्दयिष्यन्ति, उन्दयिष्यसि, उन्दयिष्यथः, उन्दयिष्यथ, उन्दयिष्यामि, उन्दयिष्यावः, उन्दयिष्यामः। आत्मनेपदपक्षे उन्दयिष्यते, उन्दयिष्येते, उन्दयिष्यन्ते, उन्दयिष्यसे, उन्दयिष्येथे, उन्दयिष्यध्वे, उन्दयिष्ये, उन्दयिष्यावहे, उन्दयिष्यामहे। लोटिपरस्मैपदपक्षे उन्दयतु, उन्दयतात्, उन्दयताम्, उन्दयन्तु, उन्दय, उन्दयतात्, उन्दयतम्, उन्दयत, उन्दयानि, उन्दयाव, उन्दयाम। आत्मनेपदपक्षे उन्दयताम्, उन्दयेताम्, उन्दयन्ताम्, उन्दयस्व, उन्दयेथाम्, उन्दयध्वम्, उन्दयै, उन्दयावहै, उन्दयामहै। ततः लङि परस्मैपदपक्षे आडजादिनाम् आटश्च औन्दयत्, औन्दयताम्, औन्दयन्, औन्दयः, औन्दयतम्, औन्दयत, औन्दयम्, औन्दयाव, औन्दयाम। आत्मनेपदपक्षे औन्दयत, औन्दयेताम्, औन्दयन्त, औन्दयथाः, औन्दयेथाम्, औन्दयध्वम्, औन्दये, औन्दयावहि, उन्दयामहि। विधिलिङ्गपरस्मैपदपक्षे उन्दयेत्, उन्दयेताम्, उन्दयेयुः, उन्दयेः, उन्दयेतम्, उन्दयेत, उन्दयेयम्, उन्दयेव, उन्दयेम। आत्मनेपदपक्षे उन्दयेत, उन्दयेयाताम्, उन्दयेरन्, उन्दयेथाः, उन्दयेयाथाम्, उन्दयेध्वम्, उन्दयेय, उन्दयेवहि, उन्दयेमहि। आशीर्लिङ्गपरस्मैपदपक्षे उन्द्यात्, उन्द्यास्ताम्, उन्द्यासुः, उन्द्याः, उन्द्यास्तम्, उन्द्यास्त, उन्द्यासम्, उन्द्यास्व, उन्द्यास्म। आत्मनेपदपक्षे उन्दयीषीष्ट, उन्दयीषीयास्ताम्, उन्दयीषीरन्, उन्दयीषीष्ठाः, उन्दयीषीयास्थाम्, उन्दयीषीध्वम्, उन्दयीषीय, उन्दयीषीवहि, उन्दयीषीमहि। ततः
लुङ्लकारः अग्रे वर्तते। तत्र विशेषः उच्यते। औन्दिदत् इति। तत्र मूले उक्तं नन्द्राः संयोगादयः इति नदराणां न द्वित्वम् औन्दिदत् इति। एवं खलु। यतः नाम अत्र अजादिः अस्ति अत्र धातुः चेदपि इन्दि इत्यस्य द्वित्वं न भवति। कुतः? नन्द्राः संयोगादयः इति च सूत्रम् अस्माभिः पूर्वं पठितमस्ति। सम्यक्। अतः दि इत्यस्य एव द्वित्वं भवति। व्याख्याता कथयति उन्द इ अत् इति स्थिते दि इत्यस्य द्वित्वम् इति भावः, नकारस्य द्वित्वं न भवति। अन्यानि सर्वाणि कार्याणि पूर्ववत्। अतः लटिपरस्मैपदपक्षे क्षन्तव्य लुङिपरस्मैपदपक्षे औन्दिदत् औन्दिदताम् औन्दिदन् औन्दिदः औन्दिदतम् औन्दिदता औन्दितम् औन्दिदाव औन्दिदाम आत्मनेपदपक्षे औन्दिदत औन्दिदेताम् औन्दिदन्त औन्दिदतथ औन्दिदथाः औन्दिदेथाम् औन्दिदध्वम् औन्दिदे औन्दिदावहि औन्दिदामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे आड्डिडत् कथयति अड्डधातुर्दोपधः। अयं दोपधः वस्तुतः दकारः अत्र अस्ति उपधाभूतः। अद्ड् इति अस्ति वस्तुतः धातुः एषः। ष्टुत्वसम्पन्नो डकारः नाम धातौ यः डकारः नाम मध्यस्थः यः डकारः श्रूयते स तु डकारः ष्टुत्वसम्पन्नः अस्ति। अतः अत्रापि दकारः संयोगादिः अस्ति इति चिन्तनीयं। कथयति ष्टुत्वसम्पन्नो डकारः अड्डि अत् इति स्थिते ष्टुत्वस्य असिद्धत्वेन दकारात् परस्य डि इत्यस्य द्वित्वमिति भावः। द्वित्वदृष्टौ ष्टुत्वं नास्ति। तद्दृष्टौ तत्र दकारः एव अस्ति। ष्टुत्वलब्धः डकारः नास्ति। अतः तत्र डि इत्यस्य एव द्वित्वं भवति। डि नाम डि इत्यस्य द्वित्वं तु न भवति, अथवा डि इत्यस्य द्वित्वं तु न भवति, अन्यथा अनिष्टं रूपं भवति स्म। समीचीनम्। अतः आड्डिडत् इत्येव अत्र भवति। सम्यक् इति लुङि विशेषः उक्तः। अधुना अस्य सर्वाणि रूपाणि अन्यानि अपि पश्यामः। भौवादिकः एषः धातुः भवति अभियोगार्थकः। तत्र णिचि अड्डि इति धातुः सिद्धः भवति। अस्य लटिपरस्मैपदपक्षे अड्डयति अड्डयतः अड्डयन्ति अड्डयसि अड्डयथः अड्डयथ अड्डयामि अड्डयावः अड्डयामः। आत्मनेपदपक्षे अड्डयते अड्डयेते अड्डयन्ते अड्डयसे अड्डयेथे अड्डयध्वे अड्डये अड्डयावहे अड्डयामहे। ततः लिटिपरस्मैपदपक्षे अड्डयाञ्चकार अड्डयाञ्चक्रतुः अड्डयाञ्चक्रुः अड्डयाञ्चकर्थ अड्डयाञ्चक्रतुः अड्डयाञ्चक्र अड्डयाञ्चकार अड्डयाञ्चकर अड्डयाञ्चक्रुव अड्डयाञ्चकृम। ततः भुविलिटि अड्डयां बभूव अड्डयां बभूवतुः अड्डयां बभूवुः अड्डयां बभूविथ अड्डयां बभूवथुः अड्डयां बभूव अड्डयां बभूव अड्डयां बभूविव अड्डयां बभूविम। ततः असिलिटि अड्डयामास अड्डयामासतुः अड्डयामासुः अड्डयामासिथ अड्डयामासथुः अड्डयामास अड्डयामास अड्डयामासिव अड्डयामासिम। ततः आत्मनेपदपक्षे अड्डयाञ्चक्रे अड्डयाञ्चक्राते अड्डयाञ्चक्रिरे अड्डयाञ्चकृषे अड्डयाञ्चक्राथे अड्डयाञ्चकृढ्वे अड्डयाञ्चक्रे अड्डयाञ्चकृवहे अड्डयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे अड्डयिता अड्डयितारौ अड्डयितारः अड्डयितासि अड्डयितास्थः अड्डयितास्थ अड्डयितास्मि अड्डयितास्वः अड्डयितास्मः। आत्मनेपदपक्षे अड्डयिता अड्डयितारौ अड्डयितारः अड्डयितासे अड्डयितासाथे अड्डयिताध्वे अड्डयिताहे अड्डयितास्वहे अड्डयितास्महे। ततः लृटिपरस्मैपदपक्षे अड्डयिष्यति अड्डयिष्यतः अड्डयिष्यन्ति अड्डयिष्यसि अड्डयिष्यथः अड्डयिष्यथ
अड्डयिष्यामि, अड्डयिष्यावः, अड्डयिष्यामः। आत्मनेपदपक्षे अड्डयिष्यते, अड्डयिष्येते, अड्डयिष्यन्ते, अड्डयिष्यसे, अड्डयिष्येथे, अड्डयिष्यध्वे, अड्डयिष्ये, अड्डयिष्यावहे, अड्डयिष्यामहे। ततः लोटिपरस्मैपदपक्षे अड्डयतु, अड्डयतात्, अड्डयताम्, अड्डयन्तु, अड्डय, अड्डयतात्, अड्डयतम्, अड्डयता, अड्डयानि, अड्डयाव, अड्डयाम। आत्मनेपदपक्षे अड्डयताम्, अड्डयेताम्, अड्डयन्ताम्, अड्डयस्व, अड्डयेथाम्, अड्डयध्वम्, अड्डयै, अड्डयावहै, अड्डयामहै। ततः लङि आड्डयत्, आड्डयताम्, आड्डयन्, आड्डयः, आड्डयतम्, आड्डयत, आड्डयम्, आड्डयाव, आड्डयाम। आत्मनेपदपक्षे आड्डयत, आड्डयेताम्, आड्डयन्त, आड्डयथाः, आड्डयेथाम्, आड्डयध्वम्, आड्डये, आड्डयावहि, आड्डयामहि। विधिनीयपरस्मैपदपक्षे अड्डयेत्, अड्डयेताम्, अड्डयेयुः, अड्डयेः, अड्डयेतम्, अड्डयेत, अड्डयेयम्, अड्डयेव, अड्डयेम। आत्मनेपदपक्षे अड्डयेत, अड्डयेयाताम्, अड्डयेरन्, अड्डयेथाः, अड्डयेयाथाम्, अड्डयेध्वम्, अड्डयेय, अड्डयेवहि, अड्डयेमहि। ततः आशीलिङ्गिपरस्मैपदपक्षे अड्यात्, अड्यास्ताम्, अड्यासुः, अड्याः, अड्यास्तम्, अड्यास्त, अड्यासम्, अड्यास्व, अड्यास्म। आत्मनेपदपक्षे अड्डयिषीष्ट, अड्डयिषीयास्ताम्, अड्डयिषीरन्, अड्डयिषीष्ठाः, अड्डयिषीयास्थाम्, अड्डयिषीढ्वम्, अड्डयिषीय, अड्डयिषीवहि, अड्डयिषीमहि। लुङि अस्माभिः पठितः एव सिद्धान्तः। अतः परस्मैपदपक्षे आड्डिडत्, आड्डिडताम्, आड्डिडन्, आड्डिडः, आड्डिडतम्, आड्डिडत, आड्डिडम्, आड्डिडाव, आड्डिडाम। आत्मनेपदपक्षे आड्डिडता, आड्डिडयताम्, आड्डिडन्त, आड्डिडथाः, आड्डिडेथाम्, आड्डिडध्वम्, आड्डिडे, आड्डिडावहि, आड्डिडामहि। लृङि परस्मैपदपक्षे आड्डयिष्यत्, आड्डयिष्यताम्, आड्डयिष्यन्, आड्डयिष्यः, आड्डयिष्यतम्, आड्डयिष्यत, आड्डयिष्यम्, आड्डयिष्याव, आड्डयिष्याम। आत्मनेपदपक्षे आड्डयिष्यत, आड्डयिष्येताम्, आड्डयिष्यन्त, आड्डयिष्यथाः, आड्डयिष्येथाम्, आड्डयिष्यध्वम्, आड्डयिष्ये, आड्डयिष्यावहि, आड्डयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे मूले आर्चिचत् इति उक्तमस्ति। अत्र व्याख्याता कथयति अर्च् इ अत्, तत्र भवन्तः नन्द्रासंयोगादेः इत्यपि मनसि स्थापयन्तु। तत्र नकारस्य द्वित्वं न भवति इत्येतस्य उदाहरणम् औन्दिदत् इति उक्तं। दकारस्य द्वित्वं न भवति इत्येतस्य उदाहरणम् आड्डिडत् इत्युक्तम्। इदानीं रेफस्य द्वित्वं न भवति, नन्द्राः इत्युक्तं खलु, तत्र त्रयः वर्णाः सन्ति, न दर, रेफस्य द्वित्वं न भवति, तस्य उदाहरणम् इदानीम् उच्यमानं वर्तते आर्चिचत् इति। व्याख्याता कथयति अर्च् इ अत इति स्थिते रेफात् परस्य चि इत्यस्य द्वित्वम् इति भावः, नाम रेफसहितस्य द्वित्वं न भवति इति भावः। यदि तस्यापि स्यात् तर्हि तु अनिष्टं रूपं स्यात् इति भावः। एवं खलु। अस्तु, ततः अत्र अर्चपूजायाम् इति धातुः खलु, भ्वादिगणे पठितः। अस्य हेतुमण्णिचि अर्चि इति धातुः भवति लटिपरस्मैपदपक्षे। अर्चयति, अर्चयतः, अर्चयन्ति, अर्चयसि, अर्चयत्थः, अर्चयथ, अर्चयामि, अर्चयावः, अर्चयामः। आत्मनेपदपक्षे अर्चयते, अर्चयेते, अर्चयन्ते, अर्चयसे, अर्चयेथे, अर्चयध्वे, अर्चये, अर्चयावहे, अर्चयामहे। ततः लीटिपरस्मैपदपक्षे अर्चयाञ्चकार, अर्चयाञ्चक्रतुः, अर्चयाञ्चक्रुः, अर्चयाञ्चकर्थ, अर्चयाञ्चक्रतुः, अर्चयाञ्चक्र, अर्चयाञ्चकार, अर्चयाञ्चकर, अर्चयाञ्चक्रुव, अर्चयाञ्चक्रिम। भुविलिटि अर्चयां बभूव, अर्चयां बभूवतुः, अर्चयां बभूवुः, अर्चयां बभूविथ, अर्चयां बभूवथुः, अर्चयां बभूव, अर्चयां बभूव, अर्चयां बभूविव, अर्चयां बभूविम। ततः असिलिटि अर्चयामास, अर्चयामासतुः, अर्चयामासुः, अर्चयामासिथ, अर्चयामासथुः, अर्चयामास, अर्चयामास, अर्चयामासिव, अर्चयामासिम। ततः
आत्मनेपदपक्षे अर्चयान् चक्रे अर्चयान् चक्राते अर्चयान् चक्रिरे अर्चयान् चक्राथे अर्चयान् चक्रुषे अर्चयान् चक्राथे अर्चयान् चक्रुड्वे अर्चयान् चक्रे अर्चयान् चक्रिवहे अर्चयान् चक्रिमहे। ततः आम् लुटि परस्मैपदपक्षे अर्चयिता अर्चयितारौ अर्चयितारः अर्चयितासि अर्चयितास्थः अर्चयितास्था अर्चयितास्मि अर्चयितास्वः अर्चयितास्मः। आत्मनेपदपक्षे अर्चयिता अर्चयितारौ अर्चयितारः अर्चयितासे अर्चयितासाथे अर्चयिताद्वे अर्चयिताहे अर्चयितास्वहे अर्चयितास्महे। लृटि परस्मैपदपक्षे अर्चयिष्यति अर्चयिष्यतः अर्चयिष्यन्ति अर्चयिष्यसि अर्चयिष्यथः अर्चयिष्यथ अर्चयिष्यामि अर्चयिष्यावः अर्चयिष्यामः। आत्मनेपदपक्षे अर्चयिष्यते अर्चयिष्येते अर्चयिष्यन्ते अर्चयिष्यसे अर्चयिष्येथे अर्चयिष्यद्वे अर्चयिष्ये अर्चयिष्यावहे अर्चयिष्यामहे। लोटि परस्मैपदपक्षे अर्चयतु अर्चयतात् अर्चयताम् अर्चयन्तु अर्चय अर्चयतात् अर्चयतम् अर्चयत अर्चयानि अर्चयाव अर्चयामः। आत्मनेपदपक्षे अर्चयताम् अर्चयेताम् अर्चयन्ताम् अर्चयस्व अर्चयेथाम् अर्चयध्वम् अर्चयै अर्चयावहै अर्चयामहै। लङि परस्मैपदपक्षे आर्चयत् आर्चयताम् आर्चयन् आर्चयः आर्चयतम् आर्चयत आर्चयम् आर्चयाव आर्चयाम। आत्मनेपदपक्षे आर्चयत आर्चयेताम् आर्चयन्त आर्चयथाः आर्चयेथाम् आर्चयध्वम् आर्चये आर्चयावहि आर्चयामहि। विधिलिङ्गि परस्मैपदपक्षे अर्चयेत् अर्चयेताम् अर्चयेयुः अर्चये अर्चयेः अर्चयेतम् अर्चयेत अर्चयेयम् अर्चयेव अर्चयेम। आत्मनेपदपक्षे अर्चयेत अर्चयेयाताम् अर्चयेरन् अर्चयेथाः अर्चयेयाथाम् अर्चयेध्वम् अर्चयेय अर्चयेवहि अर्चयेमहि। आशीलिङ्गि परस्मैपदपक्षे अर्च्यात् अर्च्यास्ताम् अर्च्यासुः अर्च्याः अर्च्यास्तम् अर्च्यास्ता अर्च्यासम् अर्च्यास्व अर्च्यास्म। आत्मनेपदपक्षे अर्चयिषीष्ट अर्चयिषीयास्ताम् अर्चयिषीरन् अर्चयिषीष्ठाः अर्चयिषीयास्थाम् अर्चयिषीढ्वम् अर्चयिषीय अर्चयिषीवहि अर्चयिषीमहि। लुङि विशेषः अस्माभिः दृष्टः एव। परस्मैपदपक्षे नन्द्रासंयोगादयः इत्यस्य प्रवृत्या आर्चिचत् आर्चिचताम् आर्चिचन् आर्चिचः आर्चिचतम् आर्चिचत आर्चिचम् आर्चिचाव आर्चिचाम। आत्मनेपदपक्षे आर्चिचत आर्चिचेताम् आर्चिचन्त आर्चिचथाः आर्चिचेथाम् आर्चिचध्वम् आर्चिचे आर्चिचावहि आर्चिचामहि। ततः अग्रे धातुः भवति नैव अग्रे लकारः भवति लृङ् लकारः। अस्य परस्मैपदपक्षे आर्चयिष्यत् आर्चयिष्यताम् आर्चयिष्यन् आर्चयिष्यः आर्चयिष्यतम् आर्चयिष्यत आर्चयिष्यम् आर्चयिष्याव आर्चयिष्याम। आत्मनेपदपक्षे आर्चयिष्यत आर्चयिष्येताम् आर्चयिष्यन्त आर्चयिष्यथाः आर्चयिष्येथाम् आर्चयिष्यध्वम् आर्चयिष्ये आर्चयिष्यावहि आर्चयिष्यामहि। इति नन्द्रासंयोगादयः इति हेतुमण्णौ अस्माकं कृते अत्र बोधितः पुनः स्मारितः। पूर्वं यद्यपि पुनः स्मारितम् इदं सूत्रं यद्यपि पूर्वं पठितमेव अस्ति इदं सूत्रम्। अस्तु नाम पूर्वं पठितं परन्तु पूर्वं सर्वम् अपि वर्णमादाय तत्र उदाहरणानि न दृष्टानि। सर्वं नाम त्रयः वर्णाः खलु नन्द्राः इति तत्त्रयमपि आदाय उदाहरणानि न दृष्टानि तानि क्रमशः अत्र सूचितानि इति। इदानीम् अग्रे धातुः भवति उब्ज इति। उब्ज आर्जवे आर्जवार्थकः अयं धातुः भवति। अयं धातुः अस्माभिः तत्र तुदादिगणे पूर्वं पठितः वर्तते। उब्जति इत्यादीनि रूपाणि अस्य दृष्टानि सन्ति। तत्र मूले व्याख्यायाञ्च लुङि विशेषः उच्यमानः वर्तते। वयम् आदौ अस्य ण्यन्तस्य लट आरभ्य आशीलिङ्गं यावत् रूपाणि कथयेम। ततः लुङि यः विशेषः अस्ति तं विशेषमपि द्रक्ष्यामः। अस्तु
तत्र लटिपरस्मैपदपक्षे उब्जयति उब्जयतः उब्जयन्ति उब्जयसि उब्जयथः उब्जयथ उब्जयामि उब्जयावः उब्जयामः आत्मनेपदपक्षे उब्जयते उब्जयेते उब्जयन्ते उब्जयसे उब्जयेथे उब्जयध्वे उब्जये उब्जयावहे उब्जयामहे। लिटिपरस्मैपदपक्षे उब्जय उब्जयाञ्चकार उब्जयाञ्चक्रतुः उब्जयाञ्चक्रुः उब्जयाञ्चकर्थ उब्जयाञ्चक्रतुः उब्जयाञ्चक्र उब्जयाञ्चकार उब्जयाञ्चक्र उब्जयाञ्चक्रुव उब्जयाञ्चक्रुम। आत्मनेपद नैव भूयिलिटि उब्जयां बभूव उब्जयां बभूवतुः उब्जयां बभूवुः उब्जयां बभूविथ उब्जयां बभूवथुः उब्जयां बभूव उब्जयां बभूव उब्जयां बभूविव उब्जयां बभूविम। ततः असिलिटि उब्जयामास उब्जयामासतुः उब्जयामासुः उब्जयामासिथ उब्जयामासथुः उब्जयामास उब्जयामास उब्जयामासिव उब्जयामासिम। ततः आत्मनेपदपक्षे उब्जयाञ्चक्रे उब्जयाञ्चक्राते उब्जयाञ्चक्रिरे उब्जयाञ्चकृषे उब्जयाञ्चक्राथे उब्जयाञ्चकृढ्वे उब्जयाञ्चक्रे उब्जयाञ्चकृवहे उब्जयाञ्चकृमहे। लुटिपरस्मैपदपक्षे उब्जयिता उब्जयितारौ उब्जयितारः उब्जयितासि उब्जयितास्थः उब्जयितास्थ उब्जयितास्मि उब्जयितास्वः उब्जयितास्मः। ततः आत्मनेपदपक्षे उब्जयिता उब्जयितारौ उब्जयितारः उब्जयितासे उब्जयितासाथे उब्जयिताध्वे उब्जयिताहे उब्जयितास्वहे उब्जयितास्महे। लृटिपरस्मैपदपक्षे उब्जयिष्यति उब्जयिष्यतः उब्जयिष्यन्ति उब्जयिष्यसि उब्जयिष्यथः उब्जयिष्यथ उब्जयिष्यामि उब्जयिष्यावः उब्जयिष्यामः। आत्मनेपदपक्षे उब्जयिष्यते उब्जयिष्येते उब्जयिष्यन्ते उब्जयिष्यसे उब्जयिष्येथे उब्जयिष्यध्वे उब्जयिष्ये उब्जयिष्यावहे उब्जयिष्यामहे। ततः लोटिपरस्मैपदपक्षे उब्जयतु उब्जयतात् उब्जयताम् उब्जयन्तु उब्जय उब्जयतात् उब्जयतम् उब्जयत उब्जयानि उब्जयाव उब्जयाम। आत्मनेपदपक्षे उब्जयताम् उब्जयेताम् उब्जयन्ताम् उब्जयस्व उब्जयेथाम् उब्जयध्वम् उब्जयै उब्जयावहै उब्जयामहे। लङि परस्मैपदपक्षे औब्जयत् तदेव आडजादिनाम आटस्थ औब्जयत् औब्जयताम् औब्जयन् औब्जयः औब्जयतम् औब्जयत औब्जयम् औब्जयाव औब्जयाम। आत्मनेपदपक्षे औब्जयत औब्जयेताम् औब्जयन्त औब्जयथाः औब्जयेथाम् औब्जयध्वम् औब्जये औब्जयावहि औब्जयामहि। ततः विलिङ्गिपरस्मैपदपक्षे उब्जयेत् उब्जयेताम् उब्जयेयुः उब्जयेः उब्जयेतम् उब्जयेत उब्जयेयम् उब्जयेव उब्जयेम उब्जयेम। आत्मनेपदपक्षे उब्जयेत उब्जयेयाताम् उब्जयेरन् उब्जयेथाः उब्जयेयाथाम् उब्जयेध्वम् उब्जयेय उब्जयेवहि उब्जयेमहि। आशीलिङ्गिपरस्मैपदपक्षे उब्जयात् उब्जयास्ताम् उब्जयासुः उब्जयाः उब्जयास्तम् उब्जयास्त उब्जयासम् उब्जयास्व उब्जयास्म। आत्मनेपदपक्षे उब्जयिषीष्ट उब्जयिषीयास्ताम् उब्जयिषीरन् उब्जयिषीष्ठाः उब्जयिषीयास्थाम् उब्जयिषीढ्वम् उब्जयिषीय उब्जयिषीवहि उब्जयिषीमहि इति इमानि अत्र रूपाणि भवन्ति। अधुना लुङि यः विशेषः उच्यमानः अस्ति तं विशेषं पठामः। व्याख्याता कथयति ननु आदौ किं कथयति उब्ज आर्जव इति मूले अस्ति खलु उब्ज आर्जवे नाम पूर्वं पठितः धातुः स्मारितः समीचीनं। ततः कथयति ननु चङि ब्जि इत्यस्य द्वित्वे लक्ष्यं किम् अस्ति तदादौ नाम प्रकृते लुङि अस्माभिः कः प्रयोगः साधनीयः चेत् औब्जिजत्। लक्ष्यं किम् अस्ति औब्जिजत्। परन्तु किं कथयति पश्यन्तु। लक्ष्यं बुद्धौ आदौ क्लियर् स्थापनीयं नाम स्पष्टतया स्थापनीयं नाम इदं रूपम् अस्माभिः साधनीयम् अस्ति इदम् अपेक्षितम् अस्ति। अस्तु कथयति व्याख्याता ननु चङि ब्जि इत्यस्य द्वित्वे एवं खलु नाम
अजादेर्द्वितीयस्येति पुरस्कृत्य हलादिशेषे एवं खलु औबिभ्जत् इति रूपं स्यात्। तत्तु न इष्यते, तदेव कथयति अग्रे। औब्जिजत् इत्येव तु इष्यते एवं खलु। यदि ब्जि इत्यस्य णिचि सति लुङि ब्जि इत्यस्य द्वित्वं स्यात् तर्हि रूपं तद् ब्जिब्जि, हलादिशेष बिब्जि, अन्यानि कार्याणि कृत्वा औबिभ्जत् इति अनिष्टं रूपं भवति स्म। परन्तु इष्यते किम्? औब्जिजत् इत्येव। औब्जिजत् इति तु तदा एव रूपं लभ्येत यदि केवलस्य जि इत्यस्य एव द्वित्वं स्यात्। कथयति तदा तत्राह उपदेशे दकारोपधोयमिति। नाम उपदेशावस्थायां तु एष धातुः दकारोपध एव अस्ति। नाम उद्ज एवं रीत्या अयं धातुः अस्ति, उद्ज। तेन किं? तेन ततश्च कथयति, ततश्च नन्द्राः संयोगादेः इति दकारस्य द्वित्वनिषेधः जि इत्यस्यैव द्वित्वमिति भावः। जि इत्यस्य एव द्वित्वं भवति एवं खलु। तर्हि अग्रे कथयति, तर्हि दकारः कुतः न श्रूयते वा न वा? यदि उपदेशावस्थायाम् अत्र अयं धातुः दोपधः वर्तते, दकारोपधः वर्तते, तर्हि तस्य श्रवणं भवेत् खलु। कथं बकारस्य श्रवणं भवति? उब्ज इति, उद्ज इति भवेत्। तथा च औब्जिजत् इति न स्यात्, औद्जिजत् इति स्यात् एवं खलु। इति चेत् तत्र कथयति भुजन्युब्जाविति, मूले पश्यन्तु। भुजन्युब्जौ पाण्युपतापयोः इति सूत्रे निपातनादस्य बः एवं खलु। एतत् सूत्रं तु अस्माभिः अग्रे पठनीयमस्ति, अग्रे पठिष्यते अस्माभिः एवं खलु। अग्रेपि कृदन्ते कृत्यप्रकरणपठनवेलायाम् इदं सूत्रम् अस्माभिः पठिष्यते। अत्र तु तस्मात् सूत्रात् केवला निपातनचर्चा क्रियमाणा वर्तते। तत् सूत्रमादाय कथयति, किम् उक्तवान्? इत्यतः भुजन्युब्जौ इति कथयति। भुजन्युब्जौ पाण्युपतापयोः इति सूत्रे निपातनात् दस्य बः इति मूले उक्तं खलु। इदानीम् अग्रे पुनः अत्र कश्चन पूर्वपक्षः, तस्य च समाधानं कथयति अग्रे। ननु द्वित्वात् प्राक् अन्तरङ्गत्वात् दकारस्य बकारादेशे सति, नाम दकारस्य बकारः निपातनवशात् क्रियते खलु। केन क्रियते? भुजन्युब्जौ पाण्युपतापयोः इति तस्य अन्तरङ्गत्वम् अस्ति। कथयति द्वित्वात् प्राक् अन्तरङ्गत्वात् दकारस्य बकारादेशे सति नन्द्रासंयोगादयः इति निषेधस्य कथमिह प्रवृत्तिः? यतोहि नन्द्रासंयोगादयः इत्यस्य निषेधस्य प्रवृत्तेः प्रागेव तत्र दकारस्य बकारः जातः वर्तते खलु। अतः तत्र दकारः एव नास्ति, तर्हि निषेधस्य प्रवृत्तिः कथं? निषेधः यदि नास्ति तर्हि औब्जिजत् इति रूपं च कथं? तर्हि औबिभ्जत् इत्येव खलु स्यात् वा न वा? इत्यतः आह सचेति मूले समाधानमुच्यते। सः च अन्तरङ्गोऽपि द्वित्वविषये नन्द्रासंयोगादयः इति निषेधात् जि शब्दस्य द्वित्वे कृते प्रवर्तते। नाम दस्य बः आदेशः यः वर्तते सः अन्तरङ्गोऽपि दस्य बत्वम् अन्तरङ्गत्वं यद् भजते, निपातनवशात् दस्य बत्वं यद् अन्तरङ्गत्वं भजते तद्विषये उच्यते। नाम दस्य बः नाम दकारस्य बकारः यः उक्तः सः अन्तरङ्गोऽपि द्वित्वविषये नाम द्वित्वस्य विषये नन्द्राः संयोगः इति निषेधात् जि शब्दस्य द्वित्वे कृते प्रवर्तते। नाम जि शब्दस्य द्वित्वे कर्तव्ये एव तत् प्रवर्तते इति भावः। इति निषेधः जि शब्दस्य द्वित्वे कृते प्रवर्तते, नाम द्वित्वं यदा कर्तव्यं भवति तदा प्रवर्तते। कथयति न तु ततः प्राक्
द्वित्वात् पूर्वं न प्रवर्तते। कथमेवमुच्यते यद्द्वित्वात् पूर्वमेव प्रवर्तेत? द्वित्वात् पूर्वं न प्रवर्तेत, द्वित्वे कृते एव प्रवर्तते दकारस्य बत्वम् इति चेत् दकारोच्चारणसामर्थ्यात्। अन्यथा दकारोच्चारणं व्यर्थं खलु स्यात्, वा न वा? दकारोच्चारणस्य किं प्रयोजनं स्यात्? दकारोच्चारणं तर्हि व्यर्थं स्यात्, एवं किल? नाम अत्र अन्येषु लकारेषु तत्र सर्वत्रापि निपातनपूर्वकतया उब्जयति, उब्जयतः इत्यादीनि रूपाणि भवन्ति, भविष्यन्ति। यानि च रूपाणि अस्माभिः आशीर्लिङ्गलकारं यावत् उक्तानि एव सन्ति। परन्तु धातुपाठे उद्ज इति रूपेण दोपधत्वेन यदि एषः धातुः दृश्यमानः वर्तते तर्हि तस्य दकारकरणस्य वैयर्थ्यं खलु स्यात्। वस्तुतः दोपधत्वेन अस्य पाठः नाम तत्र नन्द्राः संयोगादयः इत्यस्य प्रवृत्त्यर्थ एव वर्तते। अतः अयं दकारस्य बकारः अन्तरङ्गः अस्ति चेदपि द्वित्वविषये नाम जि इत्यस्य द्वित्वम् आदौ भवति। कथे द्वित्वविषये नन्द्रासंयोगः इति निषेधः जि शब्दस्य द्वित्वे कृते प्रवर्तते, द्वित्वे कृते प्रवर्तते इत्युच्यते। एवं खलु? नाम तत्र द्वित्वं भविष्यति आदौ जि इत्यस्य, ततः परतः तस्य दकारस्य बत्वं भविष्यति। यतः बत्वं यदि नास्ति, दत्वमेव अस्ति, तदा एव नन्द्राः संयोगादयः इत्यस्य निषेधस्य प्रवृत्तिः भवितुमर्हति खलु, अन्यथा कथम्? अपि च यदि दकारस्य बत्वमेव पूर्वं प्रवृत्तं तर्हि दकारोच्चारणं व्यर्थं खलु, किं प्रयोजनं? प्रयोजनमेव नास्ति, व्यर्थं खलु। उपदेशावस्थायाम् उद्ज इति भावः, एवं खलु? न तु ततः प्राक् दकारोच्चारणमेव अत्र एतादृशसिद्धान्तकल्पने, एतादृशसिद्धान्तज्ञापने प्रयोजनं भवति। क्व उपदेशावस्थायाम् उद्ज इत्येतस्य इति भावः, एवं किल? अतः औब्जिजत् इत्येव भवति इति भावः। समीचीनं। तर्हि इदानीम् अत्र रूपाणि आदौ कथयामः, ततः अग्रे एतत् सम्बद्धः एव ईषद्विचारः इतोपि उच्यमानः अस्ति, तं विचारमपि द्रक्ष्यामः। तत्र लङि परस्मैपदपक्षे औब्जिजत्, औब्जिजताम्, औब्जिजन्, औब्जिजः, औब्जिजतम्, औब्जिजत, औब्जिजम्, औब्जिजाव, औब्जिजाम इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे औब्जिजत, औब्जिजेताम्, औब्जिजन्त, औब्जिजथाः, औब्जिजेथाम्, औब्जिजध्वम्, औब्जिजे, औब्जिजावहि, औब्जिजामहि इति इमानि रूपाणि भवन्ति। लृङि परस्मैपदपक्षे औब्जयिष्यत्, औब्जयिष्यताम्, औब्जयिष्यन्, औब्जयिष्यः, औब्जयिष्यतम्, औब्जयिष्यत, औब्जयिष्यम्, औब्जयिष्याव, औब्जयिष्याम। आत्मनेपदपक्षे औब्जयिष्यत, औब्जयिष्येताम्, औब्जयिष्यन्त, औब्जयिष्यथाः, औब्जयिष्येथाम्, औब्जयिष्यध्वम्, औब्जयिष्ये, औब्जयिष्यावहि, औब्जयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। ततः अग्रे इदानीं किम् उच्यमानमस्ति तत् पश्यामः। तत्र द्रुधातोः विषये कश्चन विशेषः उच्यमानः अस्ति। द्रु इति धातुः गत्यर्थकः वर्तते। तत्र भ्वादि, दिवादि इत्यादिषु गणेषु पठितः वर्तते। तत्र च अस्य अस्माभिः प्रक्रिया अपि च रूपाणि स्रवति, शृणोति, द्रवति, प्रवति, प्लवति, च्यवतीनां वा इति सूत्रपठनवेलायाम् अस्मिन्नेव प्रकरणे पठितानि। अतः सैद्धान्तिकः विचारः विशेषेण अत्र यः उच्यमानः अस्ति सः अत्र चर्चनीयः अस्ति। तत्र
कथयति ननु दृगतौ द्रावयति लटि द्रावयति इत्यादीनि रूपाणि पूर्वमुक्तानि खलु कथयति च्यङि नाम च्यङि नाम लुङि लुङि विशेषः उच्यमानः अस्ति दृ इत्यस्य द्वित्वे उत्तरखण्डस्य वृद्ध्यावादेशयोः दृदृ इ अत उत्तरखण्डे वृद्ध्यावादेशयोः दुद्रौ इ अत दुद्राव इ अत णेर्लोपः उपधा ह्रस्वे दुद्रव इ अत अडागमः एवं खलु स्रवति शृणोति इति अभ्यासस्य इत्वे अदिद्रवति इति इष्यते एवं खलु तन्नोपपद्यते नन्द्रासंयोगादयः इति दकारस्य द्वित्वनिषेधात् एवं खलु तर्हि दृ इत्यत्र ऋ इत्यस्य एव द्वित्वं स्यात् दकारस्य तु द्वित्वं न स्यात् नन्द्रासंयोगादयः इत्यस्ति खलु निषेधः अस्ति खलु अत्र संयोगादिः दकारः अस्ति एव खलु इत्यतः अजादेरित्येवेति मूले उक्तम् अजादेः इत्येव नेह अदिद्रवत् नाम कथयति नन्द्रासंयोगादयः इत्यत्र अजादेः इत्यनुवर्तत एव इत्यर्थः कुतः अजादेर्द्वितीयस्य नाम नन्द्रादयः संयोगादयः इति तत्र नन्द्रासंयोगादयः इत्यत्र इति द्वित्वनिषेधः अजादेः धातोः एव विषयः हलादेः धातोः नास्ति कथयति आदिभूतात् अचः इति व्याख्यातं प्राक् ततश्च आदिभूतात् अचः पराः नदराः द्विर्न भवन्ति इति फलितं नेहेति अदिद्रवत् कथयति प्रकृते आदिभूतात् अचः परत्वाभावान् न दकारद्वित्वनिषेध इत्यर्थः अदिद्रपत् इति पाठे नाम क्वचित् कौमुद्याम् अदिद्रपत् इत्यपि पाठः दृश्यते इति पाठे द्राधातोर्णिचि पुकि इति पुकि द्रापि इत्यस्माद् रूपम् समीचीनम् अग्रे मूले अनुक्तोऽपि कश्चन विचारः उच्यमानः अस्ति व्याख्यात्र कथयति ननु लावस्थायाम् अडिति पक्षे लावस्थायामेव अडागमः अचः परत्वम् अस्त्येवेति चेत् नाम अचः परत्वं लभ्यते एव खलु नदराणाम् अत्र नकारदकार रकाराणाम् इति चेत् न कुतः नन्द्रासंयोगादयः इत्यत्र लिटिधातोरनभ्यासस्य इत्यतः धातोः इत्यनुवर्त्य धातुसंज्ञाकालिकादेः अचः पराः नदराः द्विर्नेति व्याख्यानादित्याहुः इति विशिष्टः कश्चन विचारः अत्र मूले अनुक्तोऽपि उक्तः अतः यदि एतावत्पर्यन्तः विषयः अवगतः तर्हि अयं विचारः अपि उद्ग्रन्थस्थः अत्र नूनमेव अवगन्तुं शक्यः तत्र न स्यात् काठिन्यम् अस्तु इदानीं तत्र कश्चन विशेषः नुमागमसम्बद्धः अग्रे पठ्यमानः वर्तते तत्र सूत्रद्वयमस्ति तत् सूत्रद्वयं पठित्वा ततः अनन्तरं वयम् एतत् सूत्रद्वयस्य यदुदाहरणं वक्ष्यते तदुदाहरणमादाय नाम यद्धातुसम्बद्धं ण्यन्तम् उदाहरणं वक्ष्यते तद्धातोः उदाहरणानि क्रमशः वक्ष्यामः एतत् सूत्रद्वयगतविशेषम् अपि वयं पश्यामः तत्र सूत्रं वर्तते रभेरशब्लिटोः इति तत्र रभेः इति षष्ठीविभक्तेः एकवचनान्तं पदं भवति अशब्लिटोः इति सप्तमीविभक्तेः द्विवचनान्तं भवति शप् च लिट् च शब्लिटौ तयोः अशब्लिटोः अत्र न शब्लिटौ अशब्लिटौ तयोः अशब्लिटोः इति नञ् तत्पुरुषसमासः नाम इतरेतरयोगद्वन्द्वगर्भनञ् तत्पुरुषसमासः भवति
व्याख्याता कथयति इदितोनुं धातोः इत्यतः नुमिति रधिजभोरचि इत्यतः अचीति च अनुवर्तते तदा रभेर्नुमिति सूत्रार्थः द्रष्टव्यः। रभेर्नुं स्यात् अचि न तु शब्लिटोः। रभेः नुमागमः भवति अचि परतः न तु शब्लिटोस्तु न इति। अचि परतः भवति परन्तु सः अच् शप् न भवेत् अथवा लिट् सम्बद्धः कश्चन सः शप् न स्यात् इति। युगपत् उदाहरणमग्रे वक्ष्यते। ततः नुमागमविधायकम् इतोपि एकं सूत्रमत्र पठन्नस्ति। सूत्रं भवति लभेश्च, एवं खलु। तत्र लभेः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तत्र प्रकृतेऽपि तदेव पूर्वदेव अनुवृत्तयः ग्राह्याः। इतोनुं धातोः इत्यतः धातोः नुम् इति अनुवर्तते। रभे रधिजपो रचि इत्यतः अचि, रभे रषब्लिटोः इत्यतः अषब्लिटोः इति च अनुवर्तते। व्याख्याता कथयति लभेरपि, यतः मूलसूत्रार्थानोक्तः खलु अतः व्याख्याता कथयन्नस्ति, लभेरपि नुं स्याद् अचि न तु शब्लिटोरित्यर्थस्य स्पष्टत्वाद् अनुक्तिः। विषयः स्पष्ट एव अस्ति खलु, अतः पुनः कुतः वक्तव्यः अयं विषयः, अतः नोक्तः इति भावः। समीचीनम् इति। रभधातोः अररम्भत्, लभधातोः च अललम्भत् इति रूपद्वयं मूले उक्तं दृश्यते। समीचीनं। तत्र प्रकृते मूलतः राभस्ये इति अयं धातुः अस्ति खलु। अयं च धातुः तत्र नाम राभस्यार्थपरकः अयं धातुः अस्माभिः पूर्वं भ्वादिगणे पठितः। एवञ्च डुलभष्प्राप्तौ इत्यपि धातुः अस्माभिः भ्वादिगणे पठितः वर्तते। समीचीनं। तत्र नाम तत्र रभधातोः णिचि, वस्तुतः पूर्वं तु अस्माभिः अत्र आरभते आरभेते आरभन्ते अथवा रभते रभेते रभन्ते इत्यादीनि रूपाणि पठितानि, लभते लभेते लभन्ते इति च। परन्तु णिचि परतः प्रकृते रभधातोः रभे रषब्लिटोः इत्यनेन नुमागमः भवति। रम्भि किमर्थं पश्यन्तु। रभेः नुं स्यात् अचि न तु शब्लिटोः, शब्लिटोः न, शप् परतः अपि च लिट् परतः नापेक्षितः। अत्र रभधातोः णिच् प्रत्यये सति शप्परकत्वं तु नास्ति एव, अतः नुमागमः भवति। मिदुजोन्त्यात् परः इति परिभाषया रेफोत्रवर्ती यः अकारः वर्तते ततः परतः आगत्य नुं तिष्ठति। रनभ इ मकारस्य अनुस्वारः परसवर्णत्वेन पुनः मकारः लभ्यते, परसवर्णत्वेन मकारः लभ्यते। रम्भि इति धातुः सम्पन्नः भवति। अस्य लटिपरस्मैपदपक्षे रम्भयति रम्भयतः रम्भयन्ति रम्भयसि रम्भयथः रम्भयथा रम्भयामि रम्भयावः रम्भयामः आत्मनेपदपक्षे रम्भयते रम्भयेते रम्भयन्ते रम्भयसे रम्भयेथे रम्भयध्वे रम्भये रम्भयावहे रम्भयामहे। लिटिपरस्मैपदपक्षे रम्भयाञ्चकार रम्भयाञ्चक्रतुः रम्भयाञ्चक्रुः रम्भयाञ्चक्रथ रम्भयाञ्चक्रतुः रम्भयाञ्चक्र रम्भयाञ्चकार रम्भयाञ्चकर रम्भयाञ्चक्रुः रम्भयाञ्चक्रुम। ततः भूविलिटि रम्भयां बभूव रम्भयां बभूवतुः रम्भयां बभूवुः रम्भयां बभूविथ रम्भयां बभूवथुः रम्भयां बभूव रम्भयां बभूव रम्भयां बभूविव रम्भयां बभूविम। असिलिटि रम्भयामास रम्भयामासतुः रम्भयामासुः रम्भयामासिथ रम्भयामासथुः रम्भयामास रम्भयामास रम्भयामासिव रम्भयामासिम। आत्मनेपदपक्षे रम्भयाञ्चक्रे रम्भयाञ्चक्राते रम्भयाञ्चक्रिरे रम्भयाञ्चक्रिषे रम्भयाञ्चक्राथे रम्भयाञ्चक्रिड्वे रम्भयाञ्चक्रे रम्भयाञ्चक्रुवहे रम्भयाञ्चक्रुमहे इति लिटिरूपाणि भवन्ति। अत्र लुङि विशेषसहितं रूपाणि अन्येषु च लकारेषु रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत्
अत्रैव अस्माभिः उपसंह्रियते मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैरुण्णैर्महर्षिभिर्हृदिवन् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च णिच् प्रकरणस्यास्य अस्माकं क्रमे एषः षष्ठः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।